श्री गणेशाय नमः। अथ श्री गुरु स्तोत्र। अखंडमंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। स्थावरं जंगमं व्याप्तं यत्किंचित् सचराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्री गुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्री गुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमाला विभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्री गुरवे नमः। अनेकजन्म सम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्री गुरवे नमः। शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्री गुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्री गुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्री गुरवे नमः। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव गुरुदेवाय नमः। अथ श्री गुरु कवचम्। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् लोकोपकारकं प्रश्नं न केनापि कृतं पुरा अद्य प्रभृति कस्यापि न ख्यातं कवचं मया। देशिकाः बहवः सन्ति मन्त्रसाधनतत्पराः न तेषां जायते सिद्धिः मन्त्रैर्वा चक्रपूजनैः। गुरोर्विधानं कवचम् अज्ञात्वा क्रियते जपः वृथा श्रमो भवेत् तस्य न सिद्धिर्मन्त्रपूजनैः। गुरुपादं पुरस्कृत्य प्राप्यते कवचं शुभं तदा मन्त्रस्य यन्त्रस्य सिद्धिर्भवति तत्क्षणात्। सुगोप्यं तु प्रजप्तव्यं न वक्तव्यं वरानने। विनियोगः। ॐ नमोस्य श्री गुरुकवच नाम मन्त्रस्य परमब्रह्म ऋषिः सर्ववेदानुज्ञो देवदेवो श्री
आदिशिवः देवता नमो हसौ हंसः हंसं क्षं मं लं वं रं यूं सोऽहं हंसः बीजं सं हं क्षं मं लं वं रं ईं शक्तिः हंसः सोऽहं कीलकं समस्त श्रीगुरुमण्डल प्रीत्यर्थे जपे विनियोगः। ध्यानम् श्रीसिद्धमानवमुखा गुरवः स्वरूपम् संसारदाहशमनं द्विभुजं त्रिनेत्रं वामाङ्गशक्तिसकला भरणैर्विभूषं ध्यायेज्जपेत् सकलसिद्धिफलप्रदं च। ॐ नमः प्रकाशानन्दनाथः तु शिखायां पातु मे सदा परशिवानन्दनाथः शिरो मे रक्षयेत् सदा परशक्तिदिव्यानन्दनाथो भाले च परिरक्षतु कामेश्वरानन्दनाथो मुखं रक्षतु सर्वधृक् दिव्यौघौ मस्तकं देवी पातु सर्वशिरः सदा कण्ठादिनाभिपर्यन्तं सिद्धौघा गुरवः प्रिये भोगानन्दनाथ गुरुः पातु दक्षिणबाहुकं समयानन्दनाथश्च सन्ततं हृदयेऽवतु सहजानन्दनाथश्च कटिं नाभिं च रक्षतु एष स्थानेषु सिद्धौघाः रक्षन्तु गुरवः सदा अधरे मानवौघाश्च गुरवः कुलनायिके गगनानन्दनाथश्च गुल्फयोः पातु सर्वदा नीलौघानन्दनाथश्च रक्षयेत् पादपृष्ठतः स्वात्मानन्दनाथ गुरुः पादाङ्गुलीश्च रक्षतु कन्दोलानन्दनाथश्च रक्षेत् पादतले सदा इत्येवं मानवौघाश्च न्यसेन्नाभ्यादिपादयोः गुरुर्मे रक्षये दुर्व्यां सलिले परमो गुरुः परापर गुरुर्वहनौ रक्षयेत् शिववल्लभे परमेष्ठी गुरुश्चैव रक्षयेत् वायुमण्डले शिवादिगुरवः साक्षात् आकाशे रक्षयेत् सदा इन्द्रो गुरुः पातु पूर्वे आग्नेयां गुरुरग्नयः दक्षे यमो गुरुः पातु नैरृत्यां निरतिर्गुरुः वरुणो गुरुः पश्चिमे वायव्यां मारुतो गुरुः उत्तरे धनदः पातु ऐशान्यामीश्वरो गुरुः ऊर्ध्वं पातु गुरुर्ब्रह्मा अनन्तो गुरुरप्यधः एवं दश दिशः पान्तु इन्द्रादिगुरवः क्रमात् शिरसः पादपर्यन्तं पान्तु दिव्यौघसिद्धयः मानवौघाश्च गुरवो व्यापकं पान्तु सर्वदा सर्वत्र गुरुरूपेण संरक्षेत् साधकोत्तमम् आत्मानं गुरुरूपं च ध्यायेन्मन्त्रं सदा बुधः इत्येवं गुरुकवचं ब्रह्मलोकेऽपि दुर्लभं तव प्रीत्या मया ख्यातं न कस्य कथितं प्रिये पूजाकाले पठेद् यस्तु जपकाले विशेषतः त्रैलोक्यदुर्लभं देवी भुक्तिमुक्तिफलप्रदं सर्वमन्त्रफलं तस्य सर्वयन्त्रफलं तथा सर्वतीर्थफलं देवी यः पठेत् कवचं गुरोः अष्टगन्धेन भूर्जे च लिख्यते चक्रसंयुतं कवचं गुरुपङ्क्तेस्तु भक्त्या च शुभवासरे
पूजयेद्धूपदीपाद्यैः सुधाभिः सितसंयुतैः तर्पयेत् गुरुमन्त्रेण साधकः शुद्धचेतसा धारयेत् कवचं देवी इह भूतभयापहम् पठेन्मन्त्री त्रिकालं हि समुक्तो भवबन्धनात् एवं कवचं परमं दिव्यसिद्धौघकलावान् श्रीगुरुदेवार्पणमस्तु। अथ श्रीगुरुस्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव गुरुदेवाय नमः। अथ श्रीगुरुकवचम्। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् लोकोपकारकं प्रश्नं न केनापि कृतं पुरा अद्य प्रभृति कस्यापि न ख्यातं कवचं मया देशिकाः बहवः सन्ति मन्त्रसाधनतत्पराः न तेषां जायते सिद्धिः मन्त्रैर्वा चक्रपूजनैः गुरोर्विधानं कवचम् अज्ञात्वा क्रियते जपः वृथा श्रमो भवेत् तस्य न सिद्धिर्मन्त्रपूजनैः गुरुपादं पुरस्कृत्य
प्रकृत्य प्राप्यते कवचं शुभां तदा मन्त्रस्य यन्त्रस्य सिद्धिर्भवति तत्क्षणात् सुगोप्यं तु प्रजप्तव्यं न वक्तव्यं वरानने विनियोगः। ॐ नमोस्य श्री गुरुकवच नाम मन्त्रस्य परमब्रह्म ऋषिः सर्ववेदानुज्ञो देवदेवो श्री आदिशिवः देवता। नमो हसौ हंसः हंसं क्षं लं वं रं यूं सोऽहं हंसः बीजं संहं क्षं लं वं रं ईं शक्तिः हंसः सोऽहं कीलकं समस्त श्री गुरुमण्डल प्रीत्यर्थे जपे विनियोगः। ध्यानम् श्री सिद्धमानवमुखा गुरवः स्वरूपं संसारदाह शमनं द्विभुजं त्रिनेत्रं वामाङ्गशक्तिसकला भरणैर्विभूषं ध्यायेज्जपेत् सकलसिद्धिफलप्रदं च। ॐ नमः प्रकाशानन्दनाथः तु शिखायां पातु मे सदा परशिवानन्दनाथः शिरो मे रक्षयेत् सदा परशक्तिदिव्यानन्दनाथो भाले च परिरक्षतु कामेश्वरानन्दनाथो मुखं रक्षतु सर्वधृक् दिव्यौघौ मस्तकं देवी पातु सर्वशिरः सदा कण्ठादिनाभिपर्यन्तं सिद्धौघा गुरवः प्रिये भोगानन्दनाथ गुरुः पातु दक्षिणबाहुकं समयानन्दनाथश्च सन्ततं हृदयेऽवतु सहजानन्दनाथश्च कटिं नाभिं च रक्षतु एष स्थानेषु सिद्धौघाः रक्षन्तु गुरवः सदा अधरे मानवौघाश्च गुरवः कुलनायिके गगनानन्दनाथश्च गुल्फयोः पातु सर्वदा नीलौघानन्दनाथश्च रक्षयेत् पादपृष्ठतः स्वात्मानन्दनाथ गुरुः पादाङ्गुलीश्च रक्षतु कन्दोलानन्दनाथश्च रक्षेत् पादतले सदा इत्येवं मानवौघाश्च न्यसेन्नाभ्यादिपादयोः गुरुर्मे रक्षये दुर्व्यां सलिले परमो गुरुः परापर गुरुर्वहनौ रक्षयेत् शिववल्लभे परमेष्ठी गुरुश्चैव रक्षयेत् वायुमण्डले शिवादिगुरवः साक्षात् आकाशे रक्षयेत् सदा इन्द्रो गुरुः पातु पूर्वे आग्नेयां गुरुरग्नयः दक्षे यमो गुरुः पातु नैरृत्यां निरतिर्गुरुः वरुणो गुरुः पश्चिमे वायव्यां मारुतो गुरुः उत्तरे धनदः पातु ऐशान्यामीश्वरो गुरुः ऊर्ध्वं पातु गुरुर्ब्रह्मा अनन्तो गुरुरप्यधः एवं दश दिशः पान्तु इन्द्रादिगुरवः क्रमात् शिरसः पादपर्यन्तं पान्तु दिव्यौघसिद्धयः मानवौघाश्च गुरवो व्यापकं पान्तु सर्वदा सर्वत्र गुरुरूपेण संरक्षेत् साधकोत्तमम् आत्मानं गुरुरूपं च ध्यायेन्मन्त्रं सदा बुधः इत्येवं गुरुकवचं ब्रह्मलोकेऽपि दुर्लभं तव प्रीत्या मया ख्यातं न कस्य कथितं प्रिये पूजाकाले पठेद् यस्तु जपकाले विशेषतः
त्रैलोक्यदुर्लभं देवी भुक्तिमुक्तिफलप्रदं सर्वमन्त्रफलं तस्य सर्वयन्त्रफलं तथा सर्वतीर्थफलं देवी यः पठेत् कवचं गुरोः अष्टगन्धेन भूर्जे च लिख्यते चक्रसंयुतं कवचं गुरुपङ्क्तेस्तु भक्त्या च शुभवासरे पूजयेद्धूपदीपाद्यैः सुधाभिः सितसंयुतैः तर्पयेत् गुरुमन्त्रेण साधकः शुद्धचेतसा धारयेत् कवचं देवी इह भूतभयापहं पठेन्मन्त्री त्रिकालं हि स मुक्तो भवबन्धनात् एवं कवचं परमं दिव्यसिद्धौघकलावान् श्रीगुरुदेवार्पणमस्तु। अथ श्रीगुरुस्तोत्रम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव गुरुदेवाय नमः। अथ श्री गुरु कवचम्। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् लोकोपकारकं प्रश्नं न केनापि कृतं पुरा अद्य प्रभृति कस्यापि
न ख्यातं कवचं मया देशिकाः बहवः सन्ति मन्त्रसाधनतत्पराः न तेषां जायते सिद्धिः मन्त्रैर्वा चक्रपूजनैः गुरोर्विधानं कवचम् अज्ञात्वा क्रियते जपः वृथा श्रमो भवेत् तस्य न सिद्धिर्मन्त्रपूजनैः गुरुपादं पुरस्कृत्य प्राप्यते कवचं शुभं तदा मन्त्रस्य यन्त्रस्य सिद्धिर्भवति तत्क्षणात् सुगोप्यं तु प्रजप्तव्यं न वक्तव्यं वरानने विनियोगः। ॐ नमोस्य श्री गुरुकवच नाम मन्त्रस्य परमब्रह्म ऋषिः सर्ववेदानुज्ञो देवदेवो श्री आदिशिवः देवता नमो हसौ हंसः हंसं क्षमं लं वं रं यूं सोऽहं हंसः बीजं संहं क्षमं लं वं रं ईं शक्तिः हंसः सोऽहं कीलकं समस्त श्री गुरुमण्डल प्रीत्यर्थे जपे विनियोगः। ध्यानम् श्री सिद्धमानवमुखा गुरवः स्वरूपं संसारदाह शमनं द्विभुजं त्रिनेत्रं वामाङ्गशक्तिसकला भरणैर्विभूषं ध्यायेज्जपेत् सकलसिद्धिफलप्रदं च। ॐ नमः प्रकाशानन्दनाथः तु शिखायां पातु मे सदा परशिवानन्दनाथः शिरो मे रक्षयेत् सदा परशक्तिदिव्यानन्दनाथो भाले च परिरक्षतु कामेश्वरानन्दनाथो मुखं रक्षतु सर्वधृक् दिव्यौघौ मस्तकं देवी पातु सर्वशिरः सदा कण्ठादिनाभिपर्यन्तं सिद्धौघा गुरवः प्रिये भोगानन्दनाथ गुरुः पातु दक्षिणबाहुकं समयानन्दनाथश्च सन्ततं हृदयेऽवतु सहजानन्दनाथश्च कटिं नाभिं च रक्षतु एष स्थानेषु सिद्धौघाः रक्षन्तु गुरवः सदा अधरे मानवौघाश्च गुरवः कुलनायिके गगनानन्दनाथश्च गुल्फयोः पातु सर्वदा नीलौघानन्दनाथश्च रक्षयेत् पादपृष्ठतः स्वात्मानन्दनाथ गुरुः पादाङ्गुलीश्च रक्षतु कन्दोलानन्दनाथश्च रक्षेत् पादतले सदा इत्येवं मानवौघाश्च न्यसेन्नाभ्यादिपादयोः गुरुर्मे रक्षये दुर्व्यां सलिले परमो गुरुः परापर गुरुर्वहनौ रक्षयेत् शिववल्लभे परमेष्ठी गुरुश्चैव रक्षयेत् वायुमण्डले शिवादिगुरवः साक्षात् आकाशे रक्षयेत् सदा इन्द्रो गुरुः पातु पूर्वे आग्नेयां गुरुरग्नयः दक्षे यमो गुरुः पातु नैरृत्यां निरतिर्गुरुः वरुणो गुरुः पश्चिमे वायव्यां मारुतो गुरुः उत्तरे धनदः पातु ऐशान्यामीश्वरो गुरुः ऊर्ध्वं पातु गुरुर्ब्रह्मा अनन्तो गुरुरप्यधः एवं दश दिशः पान्तु इन्द्रादिगुरवः क्रमात् शिरसः पादपर्यन्तं पान्तु दिव्यौघसिद्धयः मानवौघाश्च गुरवो व्यापकं पान्तु सर्वदा
सर्वत्र गुरुरूपेण संरक्षेत् साधकोत्तमम् आत्मानं गुरुरूपं च ध्यायेन्मन्त्रं सदा बुधः इत्येवं गुरुकवचं ब्रह्मलोकेऽपि दुर्लभं तव प्रीत्या मया ख्यातं न कस्य कथितं प्रिये पूजाकाले पठेद् यस्तु जपकाले विशेषतः त्रैलोक्यदुर्लभं देवी भुक्तिमुक्तिफलप्रदं सर्वमन्त्रफलं तस्य सर्वयन्त्रफलं तथा सर्वतीर्थफलं देवी यः पठेत् कवचं गुरोः अष्टगन्धेन भूर्जे च लिख्यते चक्रसंयुतं कवचं गुरुपङ्क्तेस्तु भक्त्या च शुभवासरे पूजयेत् धूपदीपाद्यैः सुधाभिः सितसंयुतैः तर्पयेत् गुरुमन्त्रेण साधकः शुद्धचेतसा धारयेत् कवचं देवी इह भूतभयापहं पठेन्मन्त्री त्रिकालं हि स मुक्तो भवबन्धनात् एवं कवचं परमं दिव्यसिद्धौघकलावान् श्रीगुरुदेवार्पणमस्तु। अथ श्रीगुरुस्तोत्रम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव
त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव गुरुदेवाय नमः। अथ श्री गुरु कवचम्। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् लोकोपकारकं प्रश्नं न केनापि कृतं पुरा अद्य प्रभृति कस्यापि न ख्यातं कवचं मया देशिकाः बहवः सन्ति मन्त्रसाधनतत्पराः न तेषां जायते सिद्धिः मन्त्रैर्वा चक्रपूजनैः गुरोर्विधानं कवचम् अज्ञात्वा क्रियते जपः वृथा श्रमो भवेत् तस्य न सिद्धिर्मन्त्रपूजनैः गुरुपादं पुरस्कृत्य प्राप्यते कवचं शुभं तदा मन्त्रस्य यन्त्रस्य सिद्धिर्भवति तत्क्षणात् सुगोप्यं तु प्रजप्तव्यं न वक्तव्यं वरानने विनियोगः। ॐ नमोस्य श्री गुरुकवच नाम मन्त्रस्य परमब्रह्म ऋषिः सर्ववेदानुज्ञो देवदेवो श्री आदिशिवः देवता नमो हसौ हंसः हंसं क्षमं लं वं रं यूं सोऽहं हंसः बीजं संहं क्षमं लं वं रं ईं शक्तिः हंसः सोऽहं कीलकं समस्त श्री गुरुमण्डल प्रीत्यर्थे जपे विनियोगः। ध्यानम्। श्री सिद्धमानवमुखा गुरवः स्वरूपं संसारदाह शमनं द्विभुजं त्रिनेत्रं वामाङ्गशक्तिसकला भरणैर्विभूषं ध्यायेज्जपेत् सकलसिद्धिफलप्रदं च। ॐ नमः प्रकाशानन्दनाथः तु शिखायां पातु मे सदा परशिवानन्दनाथः शिरो मे रक्षयेत् सदा परशक्तिदिव्यानन्दनाथो भाले च परिरक्षतु कामेश्वरानन्दनाथो मुखं रक्षतु सर्वधृक् दिव्यौघौ मस्तकं देवी पातु सर्वशिरः सदा कण्ठादिनाभिपर्यन्तं सिद्धौघा गुरवः प्रिये भोगानन्दनाथ गुरुः पातु दक्षिणबाहुकं समयानन्दनाथश्च सन्ततं हृदयेऽवतु सहजानन्दनाथश्च कटिं नाभिं च रक्षतु एष स्थानेषु सिद्धौघाः रक्षन्तु गुरवः सदा अधरे मानवौघाश्च गुरवः कुलनायिके गगनानन्दनाथश्च गुल्फयोः पातु सर्वदा नीलौघानन्दनाथश्च रक्षयेत् पादपृष्ठतः स्वात्मानन्दनाथ गुरुः पादाङ्गुलीश्च रक्षतु कन्दोलानन्दनाथश्च रक्षेत् पादतले सदा इत्येवं मानवौघाश्च न्यसेन्नाभ्यादिपादयोः गुरुर्मे रक्षये दुर्व्यां सलिले परमो गुरुः परापर गुरुर्वहनौ रक्षयेत् शिववल्लभे परमेष्ठी गुरुश्चैव रक्षयेत् वायुमण्डले शिवादिगुरवः साक्षात् आकाशे रक्षयेत् सदा इन्द्रो गुरुः पातु पूर्वे आग्नेयां गुरुरग्नयः दक्षे यमो गुरुः पातु नैरृत्यां निरतिर्गुरुः वरुणो गुरुः पश्चिमे
वायव्यां मारुतो गुरुः उत्तरे धनदः पातु ऐशान्यामीश्वरो गुरुः ऊर्ध्वं पातु गुरुर्ब्रह्मा अनन्तो गुरुरप्यधः एवं 10 दिशः पान्तु इन्द्रादिगुरवः क्रमात् शिरसः पादपर्यन्तं पान्तु दिव्यौघसिद्धयः मानवौघाश्च गुरवो व्यापकं पान्तु सर्वदा सर्वत्र गुरुरूपेण संरक्षेत् साधकोत्तमम् आत्मानं गुरुरूपं च ध्यायेन्मन्त्रं सदा बुधः इत्येवं गुरुकवचं ब्रह्मलोकेऽपि दुर्लभं तव प्रीत्या मया ख्यातं न कस्य कथितं प्रिये पूजाकाले पठेद् यस्तु जपकाले विशेषतः त्रैलोक्यदुर्लभं देवी भुक्तिमुक्तिफलप्रदं सर्वमन्त्रफलं तस्य सर्वयन्त्रफलं तथा सर्वतीर्थफलं देवी यः पठेत् कवचं गुरोः अष्टगन्धेन भूर्जे च लिख्यते चक्रसंयुतं कवचं गुरुपङ्क्तेस्तु भक्त्या च शुभवासरे पूजयेद्धूपदीपाद्यैः सुधाभिः सितसंयुतैः तर्पयेत् गुरुमन्त्रेण साधकः शुद्धचेतसा धारयेत् कवचं देवी इह भूतभयापहं पठेन्मन्त्री त्रिकालं हि स मुक्तो भवबन्धनात् एवं कवचं परमं दिव्यसिद्धौघकलावान् श्रीगुरुदेवार्पणमस्तु। अथ श्रीगुरुस्तोत्रम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः
मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। गुरुदेवाय नमः। अथ श्री गुरु कवचम्। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् लोकोपकारकं प्रश्नं न केनापि कृतं पुरा अद्य प्रभृति कस्यापि न ख्यातं कवचं मया। देशिकाः बहवः सन्ति मन्त्रसाधनतत्पराः न तेषां जायते सिद्धिः मन्त्रैर्वा चक्रपूजनैः। गुरोर्विधानं कवचम् अज्ञात्वा क्रियते जपः वृथा श्रमो भवेत् तस्य न सिद्धिर्मन्त्रपूजनैः। गुरुपादं पुरस्कृत्य प्राप्यते कवचं शुभं तदा मन्त्रस्य यन्त्रस्य सिद्धिर्भवति तत्क्षणात्। सुगोप्यं तु प्रजप्तव्यं न वक्तव्यं वरानने। विनियोगः। ॐ नमोस्य श्री गुरुकवच नाम मन्त्रस्य परमब्रह्म ऋषिः सर्ववेदानुज्ञो देवदेवो श्री आदिशिवः देवता। नमो हसौ हंसः हंसं क्षं लं वं रं यूं सोऽहं हंसः बीजं संहं क्षं लं वं रं ईं शक्तिः हंसः सोऽहं कीलकं। समस्त श्री गुरुमण्डल प्रीत्यर्थे जपे विनियोगः। ध्यानम्। श्री सिद्धमानवमुखा गुरवः स्वरूपं संसारदाह शमनं द्विभुजं त्रिनेत्रं वामाङ्गशक्तिसकला भरणैर्विभूषं ध्यायेज्जपेत् सकलसिद्धिफलप्रदं च। ॐ नमः प्रकाशानन्दनाथः तु शिखायां पातु मे सदा परशिवानन्दनाथः शिरो मे रक्षयेत् सदा। परशक्तिदिव्यानन्दनाथो भाले च परिरक्षतु कामेश्वरानन्दनाथो मुखं रक्षतु सर्वधृक्। दिव्यौघौ मस्तकं देवी पातु सर्वशिरः सदा कण्ठादिनाभिपर्यन्तं सिद्धौघा गुरवः प्रिये। भोगानन्दनाथ गुरुः पातु दक्षिणबाहुकं समयानन्दनाथश्च सन्ततं हृदयेऽवतु। सहजानन्दनाथश्च कटिं नाभिं च रक्षतु। एष स्थानेषु सिद्धौघाः रक्षन्तु गुरवः सदा। अधरे मानवौघाश्च गुरवः कुलनायिके गगनानन्दनाथश्च गुल्फयोः पातु सर्वदा। नीलौघानन्दनाथश्च रक्षयेत् पादपृष्ठतः। स्वात्मानन्दनाथ गुरुः पादाङ्गुलीश्च रक्षतु। कन्दोलानन्दनाथश्च रक्षेत् पादतले सदा। इत्येवं मानवौघाश्च न्यसेन्नाभ्यादिपादयोः गुरुर्मे रक्षये दुर्व्यां सलिले परमो गुरुः। परापर गुरुर्वहनौ रक्षयेत् शिववल्लभे
परमेष्ठी गुरुश्चैव रक्षयेत् वायुमण्डले शिवादिगुरवः साक्षात् आकाशे रक्षयेत् सदा इन्द्रो गुरुः पातु पूर्वे आग्नेयां गुरुरग्नयः दक्षे यमो गुरुः पातु नैरृत्यां निरतिर्गुरुः वरुणो गुरुः पश्चिमे वायव्यां मारुतो गुरुः उत्तरे धनदः पातु ऐशान्यामीश्वरो गुरुः ऊर्ध्वं पातु गुरुर्ब्रह्मा अनन्तो गुरुरप्यधः एवं दश दिशः पान्तु इन्द्रादिगुरवः क्रमात् शिरसः पादपर्यन्तं पान्तु दिव्यौघसिद्धयः मानवौघाश्च गुरवो व्यापकं पान्तु सर्वदा सर्वत्र गुरुरूपेण संरक्षेत् साधकोत्तमम् आत्मानं गुरुरूपं च ध्यायेन्मन्त्रं सदा बुधः इत्येवं गुरुकवचं ब्रह्मलोकेऽपि दुर्लभं तव प्रीत्या मया ख्यातं न कस्य कथितं प्रिये पूजाकाले पठेद् यस्तु जपकाले विशेषतः त्रैलोक्यदुर्लभं देवी भुक्तिमुक्तिफलप्रदं सर्वमन्त्रफलं तस्य सर्वयन्त्रफलं तथा सर्वतीर्थफलं देवी यः पठेत् कवचं गुरोः अष्टगन्धेन भूर्जे च लिख्यते चक्रसंयुतं कवचं गुरुपङ्क्तेस्तु भक्त्या च शुभवासरे पूजयेद्धूपदीपाद्यैः सुधाभिः सितसंयुतैः तर्पयेत् गुरुमन्त्रेण साधकः शुद्धचेतसा धारयेत् कवचं देवी इह भूतभयापहं पठेन्मन्त्री त्रिकालं हि स मुक्तो भवबन्धनात् एवं कवचं परमं दिव्यसिद्धौघकलावान् श्रीगुरुदेवार्पणमस्तु। अथ श्रीगुरुस्तोत्रम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः।
शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव गुरुदेवाय नमः। अथ श्री गुरु कवचम्। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् लोकोपकारकं प्रश्नं न केनापि कृतं पुरा अद्य प्रभृति कस्यापि न ख्यातं कवचं मया देशिकाः बहवः सन्ति मन्त्रसाधनतत्पराः न तेषां जायते सिद्धिः मन्त्रैर्वा चक्रपूजनैः गुरोर्विधानं कवचम् अज्ञात्वा क्रियते जपः वृथा श्रमो भवेत् तस्य न सिद्धिर्मन्त्रपूजनैः गुरुपादं पुरस्कृत्य प्राप्यते कवचं शुभं तदा मन्त्रस्य यन्त्रस्य सिद्धिर्भवति तत्क्षणात् सुगोप्यं तु प्रजप्तव्यं न वक्तव्यं वरानने विनियोगः। ॐ नमोस्य श्री गुरुकवच नाम मन्त्रस्य परमब्रह्म ऋषिः सर्ववेदानुज्ञो देवदेवो श्री आदिशिवः देवता नमो हसौ हंसः हंसं क्षं लं वं रं यूं सोऽहं हंसः बीजं संहं क्षं लं वं रं ईं शक्तिः हंसः सोऽहं कीलकं समस्त श्रीगुरुमण्डल प्रीत्यर्थे जपे विनियोगः। ध्यानम् श्रीसिद्धमानवमुखा गुरवः स्वरूपं संसारदाहशमनं द्विभुजं त्रिनेत्रं वामाङ्गशक्तिसकला भरणैर्विभूषं ध्यायेज्जपेत् सकलसिद्धिफलप्रदं च। ॐ नमः प्रकाशानन्दनाथः तु शिखायां पातु मे सदा परशिवानन्दनाथः शिरो मे रक्षयेत् सदा परशक्तिदिव्यानन्दनाथो भाले च परिरक्षतु कामेश्वरानन्दनाथो मुखं रक्षतु सर्वधृक् दिव्यौघौ मस्तकं देवी पातु सर्वशिरः सदा कण्ठादिनाभिपर्यन्तं सिद्धौघा गुरवः प्रिये भोगानन्दनाथ गुरुः पातु दक्षिणबाहुकं समयानन्दनाथश्च सन्ततं हृदयेवतु सहजानन्दनाथश्च कटिं नाभिं च रक्षतु एष स्थानेषु सिद्धौघाः रक्षन्तु गुरवः सदा अधरे मानवौघाश्च गुरवः कुलनायिके गगनानन्दनाथश्च गुल्फयोः पातु सर्वदा नीलौघानन्दनाथश्च रक्षयेत् पादपृष्ठतः
स्वात्मानन्दनाथ गुरुः पादाङ्गुलीश्च रक्षतु कन्दोलानन्दनाथश्च रक्षेत्पादतले सदा इत्येवं मानवौघाश्च न्यसेन्नाभ्यादिपादयोः गुरुर्मे रक्षये दुर्व्यां सलिले परमो गुरुः परापर गुरुर्वहनौ रक्षयेत् शिववल्लभे परमेष्ठी गुरुश्चैव रक्षयेत् वायुमण्डले शिवादिगुरवः साक्षात् आकाशे रक्षयेत् सदा इन्द्रो गुरुः पातु पूर्वे आग्नेयां गुरुरग्नयः दक्षे यमो गुरुः पातु नैरृत्यां निरतिर्गुरुः वरुणो गुरुः पश्चिमे वायव्यां मारुतो गुरुः उत्तरे धनदः पातु ऐशान्यामीश्वरो गुरुः ऊर्ध्वं पातु गुरुर्ब्रह्मा अनन्तो गुरुरप्यधः एवं दश दिशः पान्तु इन्द्रादिगुरवः क्रमात् शिरसः पादपर्यन्तं पान्तु दिव्यौघसिद्धयः मानवौघाश्च गुरवो व्यापकं पान्तु सर्वदा सर्वत्र गुरुरूपेण संरक्षेत् साधकोत्तमम् आत्मानं गुरुरूपं च ध्यायेन्मन्त्रं सदा बुधः इत्येवं गुरुकवचं ब्रह्मलोकेऽपि दुर्लभं तव प्रीत्या मया ख्यातं न कस्य कथितं प्रिये पूजाकाले पठेद् यस्तु जपकाले विशेषतः त्रैलोक्यदुर्लभं देवी भुक्तिमुक्तिफलप्रदं सर्वमन्त्रफलं तस्य सर्वयन्त्रफलं तथा सर्वतीर्थफलं देवी यः पठेत् कवचं गुरोः अष्टगन्धेन भूर्जे च लिख्यते चक्रसंयुतं कवचं गुरुपङ्क्तेस्तु भक्त्या च शुभवासरे पूजयेद्धूपदीपाद्यैः सुधाभिः सितसंयुतैः तर्पयेत् गुरुमन्त्रेण साधकः शुद्धचेतसा धारयेत् कवचं देवी इह भूतभयापहं पठेन्मन्त्री त्रिकालं हि स मुक्तो भवबन्धनात् एवं कवचं परमं दिव्यसिद्धौघकलावान् श्रीगुरुदेवार्पणमस्तु। अथ श्रीगुरुस्तोत्रम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः
तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव गुरुदेवाय नमः। अथ श्री गुरु कवचम्। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् लोकोपकारकं प्रश्नं न केनापि कृतं पुरा अद्य प्रभृति कस्यापि न ख्यातं कवचं मया देशिकाः बहवः सन्ति मन्त्रसाधनतत्पराः न तेषां जायते सिद्धिः मन्त्रैर्वा चक्रपूजनैः गुरोर्विधानं कवचम् अज्ञात्वा क्रियते जपः वृथा श्रमो भवेत् तस्य न सिद्धिर्मन्त्रपूजनैः गुरुपादं पुरस्कृत्य प्राप्यते कवचं शुभं तदा मन्त्रस्य यन्त्रस्य सिद्धिर्भवति तत्क्षणात् सुगोप्यं तु प्रजप्तव्यं न वक्तव्यं वरानने विनियोगः। ॐ नमोस्य श्री गुरुकवच नाम मन्त्रस्य परमब्रह्म ऋषिः सर्ववेदानुज्ञो देवदेवो श्री आदिशिवः देवता नमो हसौ हंसः हंसं क्षमं लं वं रं यूं सोऽहं हंसः बीजं संहं क्षमं लं वं रं ईं शक्तिः हंसः सोऽहं कीलकं समस्त श्रीगुरुमण्डल प्रीत्यर्थे जपे विनियोगः। ध्यानम्। श्रीसिद्धमानवमुखा गुरवः स्वरूपं संसारदाहशमनं द्विभुजं त्रिनेत्रं वामाङ्गशक्तिसकला भरणैर्विभूषं ध्यायेज्जपेत् सकलसिद्धिफलप्रदं च। ॐ नमः प्रकाशानन्दनाथः तु शिखायां पातु मे सदा परशिवानन्दनाथः शिरो मे रक्षयेत् सदा परशक्तिदिव्यानन्दनाथो भाले च परिरक्षतु कामेश्वरानन्दनाथो मुखं रक्षतु सर्वधृक् दिव्यौघौ मस्तकं देवी पातु सर्वशिरः सदा कण्ठादिनाभिपर्यन्तं सिद्धौघा गुरवः प्रिये भोगानन्दनाथ गुरुः पातु दक्षिणबाहुकं समयानन्दनाथश्च सन्ततं हृदयेवतु
सहजानन्दनाथश्च कटिं नाभिं च रक्षतु एष स्थानेषु सिद्धौघाः रक्षन्तु गुरवः सदा अधरे मानवौघाश्च गुरवः कुलनायिके गगनानन्दनाथश्च गुल्फयोः पातु सर्वदा नीलौघानन्दनाथश्च रक्षयेत्पादपृष्ठतः स्वात्मानन्दनाथ गुरुः पादाङ्गुलीश्च रक्षतु कन्दोलानन्दनाथश्च रक्षेत्पादतले सदा इत्येवं मानवौघाश्च न्यसेन्नाभ्यादिपादयोः गुरुर्मे रक्षये दुर्व्यां सलिले परमो गुरुः परापर गुरुर्वहनौ रक्षयेत् शिववल्लभे परमेष्ठी गुरुश्चैव रक्षयेत् वायुमण्डले शिवादिगुरवः साक्षात् आकाशे रक्षयेत् सदा इन्द्रो गुरुः पातु पूर्वे आग्नेयां गुरुरग्नयः दक्षे यमो गुरुः पातु नैरृत्यां निरतिर्गुरुः वरुणो गुरुः पश्चिमे वायव्यां मारुतो गुरुः उत्तरे धनदः पातु ऐशान्यामीश्वरो गुरुः ऊर्ध्वं पातु गुरुर्ब्रह्मा अनन्तो गुरुरप्यधः एवं दश दिशः पान्तु इन्द्रादिगुरवः क्रमात् शिरसः पादपर्यन्तं पान्तु दिव्यौघसिद्धयः मानवौघाश्च गुरवो व्यापकं पान्तु सर्वदा सर्वत्र गुरुरूपेण संरक्षेत् साधकोत्तमम् आत्मानं गुरुरूपं च ध्यायेन्मन्त्रं सदा बुधः इत्येवं गुरुकवचं ब्रह्मलोकेऽपि दुर्लभं तव प्रीत्या मया ख्यातं न कस्य कथितं प्रिये पूजाकाले पठेद् यस्तु जपकाले विशेषतः त्रैलोक्यदुर्लभं देवी भुक्तिमुक्तिफलप्रदं सर्वमन्त्रफलं तस्य सर्वयन्त्रफलं तथा सर्वतीर्थफलं देवी यः पठेत् कवचं गुरोः अष्टगन्धेन भूर्जे च लिख्यते चक्रसंयुतं कवचं गुरुपङ्क्तेस्तु भक्त्या च शुभवासरे पूजयेद्धूपदीपाद्यैः सुधाभिः सितसंयुतैः तर्पयेत् गुरुमन्त्रेण साधकः शुद्धचेतसा धारयेत् कवचं देवी इह भूतभयापहं पठेन्मन्त्री त्रिकालं हि स मुक्तो भवबन्धनात् एवं कवचं परमं दिव्यसिद्धौघकलावान् श्रीगुरुदेवार्पणमस्तु। अथ श्रीगुरुस्तोत्रम् अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयं व्यापि यत्सर्वं त्रैलोक्यं सचराचरं
तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यः तस्मै श्रीगुरवे नमः। चैतन्यः शाश्वतः शान्तः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढः तत्त्वमालाविभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथः मद्गुरुः श्रीजगद्गुरुः मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव गुरुदेवाय नमः। अथ श्री गुरु कवचम्। श्री ईश्वर उवाच शृणु देवि प्रवक्ष्यामि गुह्याद्गुह्यतरं महत् लोकोपकारकं प्रश्नं न केनापि कृतं पुरा अद्य प्रभृति कस्यापि न ख्यातं कवचं मया। देशिकाः बहवः सन्ति मन्त्रसाधनतत्पराः न तेषां जायते सिद्धिः मन्त्रैर्वा चक्रपूजनैः। गुरोर्विधानं कवचम् अज्ञात्वा क्रियते जपः वृथा श्रमो भवेत् तस्य न सिद्धिर्मन्त्रपूजनैः। गुरुपादं पुरस्कृत्य प्राप्यते कवचं शुभं तदा मन्त्रस्य यन्त्रस्य सिद्धिर्भवति तत्क्षणात्। सुगोप्यं तु प्रजप्तव्यं न वक्तव्यं वरानने। विनियोगः। ॐ नमोस्य श्री गुरुकवच नाम मन्त्रस्य परमब्रह्म ऋषिः सर्ववेदानुज्ञो देवदेवो श्री आदिशिवः देवता। नमो हसौ हंसः हंसं क्षं लं वं रं यूं सोऽहं हंसः बीजं सं हं क्षं लं वं रं ईं शक्तिः हंसः सोऽहं कीलकं। समस्त श्री गुरुमण्डल प्रीत्यर्थे जपे विनियोगः। ध्यानम्। श्री सिद्धमानवमुखा गुरवः स्वरूपं संसारदाहशमनं द्विभुजं त्रिनेत्रं वामाङ्गशक्तिसकला भरणैर्विभूषं ध्यायेज्जपेत् सकलसिद्धिफलप्रदं च। ॐ नमः प्रकाशानन्दनाथः तु शिखायां पातु मे सदा। परशिवानन्दनाथः शिरो मे रक्षयेत् सदा। परशक्तिदिव्यानन्दनाथो भाले च परिरक्षतु।
कामेश्वरानन्दनाथो मुखं रक्षतु सर्वधृक् दिव्यौघौ मस्तकं देवी पातु सर्वशिरः सदा कण्ठादिनाभिपर्यन्तं सिद्धौघा गुरवः प्रिये भोगानन्दनाथ गुरुः पातु दक्षिणबाहुकं समयानन्दनाथश्च सन्ततं हृदयेऽवतु सहजानन्दनाथश्च कटिं नाभिं च रक्षतु एष स्थानेषु सिद्धौघाः रक्षन्तु गुरवः सदा अधरे मानवौघाश्च गुरवः कुलनायिके गगनानन्दनाथश्च गुल्फयोः पातु सर्वदा नीलौघानन्दनाथश्च रक्षयेत्पादपृष्ठतः स्वात्मानन्दनाथ गुरुः पादाङ्गुलीश्च रक्षतु कन्दोलानन्दनाथश्च रक्षेत्पादतले सदा इत्येवं मानवौघाश्च न्यसेन्नाभ्यादिपादयोः गुरुर्मे रक्षये दुर्व्यां सलिले परमो गुरुः परापर गुरुर्वहनौ रक्षयेत् शिववल्लभे परमेष्ठी गुरुश्चैव रक्षयेत् वायुमण्डले शिवादिगुरवः साक्षात् आकाशे रक्षयेत् सदा इन्द्रो गुरुः पातु पूर्वे आग्नेयां गुरुरग्नयः दक्षे यमो गुरुः पातु नैरृत्यां निरतिर्गुरुः वरुणो गुरुः पश्चिमे वायव्यां मारुतो गुरुः उत्तरे धनदः पातु ऐशान्यामीश्वरो गुरुः ऊर्ध्वं पातु गुरुर्ब्रह्मा अनन्तो गुरुरप्यधः एवं दश दिशः पान्तु इन्द्रादिगुरवः क्रमात् शिरसः पादपर्यन्तं पान्तु दिव्यौघसिद्धयः मानवौघाश्च गुरवो व्यापकं पान्तु सर्वदा सर्वत्र गुरुरूपेण संरक्षेत् साधकोत्तमम् आत्मानं गुरुरूपं च ध्यायेन्मन्त्रं सदा बुधः इत्येवं गुरुकवचं ब्रह्मलोकेऽपि दुर्लभं तव प्रीत्या मया ख्यातं न कस्य कथितं प्रिये पूजाकाले पठेद् यस्तु जपकाले विशेषतः त्रैलोक्यदुर्लभं देवी भुक्तिमुक्तिफलप्रदं सर्वमन्त्रफलं तस्य सर्वयन्त्रफलं तथा सर्वतीर्थफलं देवी यः पठेत् कवचं गुरोः अष्टगन्धेन भूर्जे च लिख्यते चक्रसंयुतां कवचं गुरुपङ्क्तेस्तु भक्त्या च शुभवासरे पूजयेद्धूपदीपाद्यैः सुधाभिः सितसंयुतैः तर्पयेत् गुरुमन्त्रेण साधकः शुद्धचेतसा धारयेत् कवचं देवी इह भूतभयापहं पठेन्मन्त्री त्रिकालं हि स मुक्तो भवबन्धनात् एवं कवचं परमं दिव्यसिद्धौघकलावान् श्रीगुरुदेवार्पणमस्तु।